जयत्याश्रितसन्त्रासध्वान्तविध्वंसनोदयः प्रभावान् सीतया देव्या परमव्योमभास्करः। जय जय महावीर महाधीरधौरेय देवासुरसमरसमयसमुदितनिखिल निर्जरनिर्धारित निरवधिकमाहात्म्या दशवदनदमितदैवतपरिषदभ्यर्थित दाशरथिभावा दिनकरकुलकमलदिवाकरा दिविशदधिपतिरनसहचरणचतुरदशरथ चरमर्णविमोचना कोसलसुता कुमारभावकञ्चुकितकारणाकारा कौमारकेलिगोपायितकौशिकाध्वरा रणाद्वरदुर्यभव्यदिव्यास्त्रबृन्दवन्दिता प्रणतजनविमथविमथनदुर्ललितदोर्ललिता तनुतरविशिखविताडनविगडितविशरारुशरारुताटका ताटकेया जटकिरणशकलधरजटिलनटपतिमकुटतटनटनपटुविबुधसरिदतिबहुल मधुगळनललितपदनलिनरज उपमृदितनिजवृजिनजहदुपलतनुरुचिर परममुनिवर युवतिनुता कुशिकसुतकथितविदितनवविविधकथा मैथिलनगरसुलोचनालोचनचकोरचन्द्र खण्डपरशुकोदण्डप्रकाण्डखण्डनशौण्डभुजदण्ड चण्डकरकिरणमण्डलबोधितपुण्डरीकवनरुचिलुण्टाकलोचना मोचितजनकहृदयशङ्कातङ्का परिहृतनिखिलनरपतिवरनजनकदुहितृकुशतटविहरणसमुचितकरतला शतकोटिशतगुणकठिनपरशुधरमुनिवरकरधृत दुरवनमतमनिजदनुराकर्षणप्रकाशित पारमेष्ठ्य क्रतुहरशिखरिकन्तुकविहृत्युन्मुख जगदरुन्तुदजितहरिदन्तिदन्तदन्तुरदशवदनदमनकुशल दशशतभुजमुखनृपतिकुल रुधिरझरभरितपृथुतरतटाकतर्पित पितृकभृगुपतिसुगतिविहतिकरणतपरुडिषुपरिघ अनृतभयमुषितहृदयपितृवचनपालनप्रतिज्ञावज्ञातयौवराज्य निषादराजसौहृदसूचितसौशील्यसागरा भरद्वाजशासनपरिगृहीतविचित्रचित्रकूटगिरिकटकतटरम्यावसथ अनन्यशासनीया प्रणतभरतमकुटतटसुगडितपादुकाग्रयाभिषेकनिर्वर्तितसर्वलोकयोगक्षेमा पिशितरुचिविहितदुरितवलमथनतनयफलिभुगनुगति सरभसशयनतृणशकलपरिपतनभयचकित सकलसुरमुनिवरबहुमतमहास्रसामर्थ्या द्रुहिणहरवलमथनदुरारक्षशरलक्षा दण्डकातपोवनजङ्गमपारिजाता विराधहरिणशार्दूला विलुलितबहुफलमकखलमरजनिचरमृगय मृगयारम्भसम्भृत क्षीरभृदनुरोधा त्रिशिरःशिरस्त्रितयतिमिरनिरासवासरकरा दूषणजलनिधिशोषणतोषितऋषिगणघोषितविजयघोषणां खरतरखरतरुखण्डनचण्डपवनां द्विसप्तरक्षसहस्रनळवनविलोलनमहाकलभा असहायशूरा अनपायसाहसां महितमहामृतदर्शनमुदितमैथिलीदृढतर परिरम्भनविभवविरोपितविकटवीरव्रणां मारीच मायामृगचर्मपरिकर्मितनिर्भरदर्भास्तरणां। विक्रमयशोलाभविक्रीतजीवितगृध्रराजदेहदिदक्षालक्षितभक्तजनदाक्षिण्या कल्पितविबुधभावकबन्धाभिनन्दिता अवन्ध्यमहिममुनिजनभजनमुषितहृदयकलुषशबरीमोक्षसाक्षिभूता प्रभञ्जनतनयभावुकभाषितरञ्जितहृदया तरणिसुतशरणागतिपरतन्त्रीकृतस्वातन्त्र्या दृढघटितकैलासकोटिविकटदुन्दुभिकङ्कालकूटदूरविक्षेपदक्षदक्षिणेतर पादाङ्गुष्ठधरचलनविश्वस्तसुहृदाशया अतिपृथुलबहुविटपि गिरिधरणिविवरयुगपदुदय विवृतचित्रपुङ्खवैचित्र्या विपुलभुजशैलमूलनिबिडनिपीडितरावणरणरणक जनकचतुरुदधि विहरण चतुरकपिकुलपति हृदय विशालशिलातलदारुण दारुणशिलीमुख अपार पारावार परिखा परिवृत परपुर परिसृत दवदहन जवन पवन भव कपिवर परिष्वङ्ग भावित सर्वस्वदाना अहितर सहोदर रक्षः परिग्रह विसंवादि विविध सचिव विस्रम्भन समय संरम्भ समुजृम्भित सर्वेश्वर भावा सकृत् प्रपन्न जन संरक्षण दीक्षिता वीर सत्यव्रता प्रतिशयन भूमिका भूषित पयोधि पुलिना प्रलय शिखि परुष विशिख शिखा शोषिता कूपार वारिपूरा प्रबल रिपु कलह कुतुक चटुल कपिकुल करतल तूलित हृतगिरि निकर साधित सेतुपथ सीमा सीमन्तित समुद्रा द्रुतगति तरुमृगवरूथिनी निरुद्ध लङ्कावरोध वेपथुलास्य लीलोपदेश देशिगधनुर्ज्या घोषा गगनचर कनकगिरि गरिमधर निगममय निज गरुड गरुद निल लवगलित लिशवदन शरकदना अकृतचर वनचर रणकरण वैलक्ष्य कूनीताक्ष बहुविध रक्षोबलाध्यक्ष वक्षः कवाट पाटन पटिम साटोपकोपावलेप कटुरट तटनिटङ्कृत चटुल कठोर कार्मुक विनिर्गत विशङ्कट विशिख विताडन विगडित मकुट विह्वल विश्रवस्तनय विश्रम समय विश्रानन विख्यात विक्रमा कुम्भकर्ण कुलगिरि विदलन दम्भोलिभूत निःशङ्क कङ्कपत्रा अभिचरण हुतवह परिचरण विघटन सरभस परिपतत् अपरिमित कपिबल जलधि लहरि कलकलरव कुपित मघवजिदभिहनन कृदनुज साक्षिक राक्षस द्वन्द्वयुद्धा अप्रतिद्वन्द्व पौरुषा त्र्यम्बक समधिक घोरास्राडम्बरा सारथि हृतरथ सत्रप शात्रव सत्यापित प्रतापा शीतशरकृतलवन दशमुख मुख दशक निपतन पुनरुदय दरगलित जनित तर तरल हरिहय नयन नलिन वन रुचि खचित कथल निपतित सुरतरु कुसुम वितति सुरभितरथ पथा अखिल जगदधिक भुज बल वर बल दश लपन लपन दशक लवन जनित कदन परवशर जनिचर युवति विलपन वचन समविषय निगम शिखर निखर मुखर मुख मुनिवर परिपनिता अभिगत शतमख हुतवह पितृपति निरुति वरुण पवन धनद गिरिश मुख सुरपति नुति मुदिता अमितमति विधि विदित कथित निज विभव जलधि पृषतलव विगत भय विबुध परिबृढ विबोधित वीरशयन शायित वानर पृतनौग स्वसमय विगडित सुगडित सहृदय सहधर्मचारिणीका विभीषण वशं वदीकृत लङ्कैश्वर्य निष्पन्न कृत्या खपुष्पित रिपुपक्षा पुष्पकरभसगति गोष्पतीकृत गगनार्णव प्रतिज्ञार्णवत्तरण कृतक्षण भरत मनोरथ संहित सिंहासनाधिरूढा स्वामिन् राघव सिंहा हाटक गिरिकटक लटः पादपीठ निकट तट परिलुटित निखिल नृपति किरीट कोटि विविध मणिगण किरण निकर नीराजित। चरणराजीवा दिव्यभौमाध्योद्यादिदैवता पितृवधकुपितपरशुधरमुनिविहित नृपहनन कदनपूर्वकालप्रभव शतगुणप्रतिष्ठापित धार्मिकराजवंशा शुभचरितरत भरत खर्वित गर्व गन्धर्व यूथ गीत विजय गाथा शता शासित मधुसुत शत्रुघ्न सेविता कुशलव परिगृहीत कुलगाथा विशेषा विधिवश परिणमदमर भनिति कविवर रचित निज चरित निबन्धन निशमन निर्वृता सर्वजन सम्मानिता पुनरुपस्थापित विमानवर विश्रानन प्रीणित वैश्रवण विश्रावित यशः प्रपञ्चा पञ्चतापन्न मुनिकुमार सञ्जीवनामृत त्रेतायुग प्रवर्तित कार्तयुग वृत्तान्त अविकल बहु सुवर्ण हयमख सहस्र निर्वहन निर्वर्तित निज वर्णाश्रमधर्मा सर्वकर्म समाराध्या सनातनधर्मा साकेत जनपद जनि धनिक जङ्गम ततितर जन्तु जात दिव्यगतिदान दर्शित नित्य निस्सीम वैभवा भवतपन तापित भक्तजन भद्रा रामा श्रीरामभद्रा नमस्ते पुनस्ते नमः। चतुर्मुखैश्वरमुखै पुत्रपौत्रादिशालिने नमः सीता समेताय रामाय गृहमेधिने। कविकथकसिंहकथितं कठोरसुकुमारगुम्भगम्भीरं भवभयभेषजमेतत्पठत महावीरवैभवं सुधियः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। जय श्रीराम।